अग्रे अस्ति त्वं पठसि युवां पठतः इत्यस्य उत्तम पुरुषवाक्यं भवति। तो अहं पठामि आवां पठावः, ये सही हो जाएगा। आगे शक धातोः लट लकारे त्रिषु पुरुषेषु बहुवचन रूपम चिनोतु। तो ये सही हो जाएगा। शक्नुवन्ति शक्नुतो शक्नुमः। अग्रे अस्ति ग्रह धातोः लट् लकारस्य उत्तम पुरुषस्य बहुवचन रूपम चिनोतु। तो यहाँ पर सही हो जाएगा गृहीमः। आगे गम धातोः लंग लकार रूपम रिक्तस्थानाय चिनोतु। मित्राणि ग्रीष्मावकाशे कुत्र अगच्छन्। तुम्हारा ये हो जाएगा अगच्छन्। अग्रे छात्रा विद्यालयं गतवती इत्यस्मिन् वाक्ये कर्तृपदस्य क्रियापदस्य च पुल्लिंग रूपयुक्तं शुद्धं रूपं चिनोतु। तो यहाँ पर छात्रः विद्यालयं गतवान्। अग्रे हस कतवतु इत्यस्य स्त्रीलिंगे संयुक्त रूपम चिनोतु। तो हसितवती सही हो जाएगा। वाक्यं पूरयितुं लृट् लकारस्य शुद्धं रूपं चिनोतु। भवन्तः धर्मं तो पालयिष्यन्ति। समझेगा। ऐच्छन् इत्यत्र कः अर्थः। तो भूतकालार्थः। रिक्तस्थानं पूरयितुं समुचितं तुमुन् प्रत्यान्तं पदं चिनोतु। बालाः क्रीडांगणं गच्छन्ति। तो क्रीडितुं। कृत्वा इत्यत्र प्रत्ययः अस्ति। तो कत्। विज्ञाय इत्यस्य शुद्धं विभागं चिनोतु। तो हमारे जगत तीसरा बी संकलनम ज्या संकलनम लेप। अस्ति इति क्रियापदस्य तुमनान्त रूपं चिनोतु। तो भवितुम। कालिकं वाक्यं चिनोतु। कृष्णः बाल्यकाले नवनीत चोरयति स्म। ये हमारा चौथा सही हो जाएगा। गृहे किं भवति इति चिनोतु। तो व्यजनम।
परिधान वस्त्रस्य नाम चिनोतु। तो उरुकम। यानस्य नाम चिनोतु। त्रिचक्रयानम। चतुर्थी अंत पदम चिनोतु। तो बालकाय। शाखासु इत्यत्र का विभक्ति किं च वचनम। तो सप्तमी बहुवचनम। शुद्ध रूपम चिनोतु। दीपावली अद्वितीया। तो यहाँ पर हो जाए सर्वेषु उत्सवेषु। सही हो जाएगा। उचित विभक्ति रूपम रिक्तस्थानाय चिनोतु। संस्कृतम भाषाणाम जननी अस्ति। तो यहाँ पर हो जाएगा सर्वासाम। उचितेन पदेन रिक्तस्थानं पूरयतु। लेखम विलिखति। तो यहाँ पर हो जाएगा लेखन्या। रिक्तस्थानाय उचितं पदं चिनोतु। रुग्णः वैद्यालयं गच्छति। तो यहाँ पर आरोग्याय। चौथा सही हो जाएगा। शिक्षिका पदस्य रिक्तस्थानाय समुचितां विभक्तिं चिनोतु। छात्राः सह जन्तुशालां गच्छन्ति। तो शिक्षिकाभिः। शुकस्य कः वर्णः भवति। तो हरितः। पठितुम् योग्यवस्तुनः नाम चिनोतु। तो ग्रंथः। रिक्तस्थानाय उचितं पदं चिनोतु। तत्र पाठयन्ति। तो यहाँ पर यह भवन्तः। उचित अव्ययपदेन प्रश्न निर्माणं करोतु। सीता रामेण न गच्छति। तो यहाँ पर होना चाहिए था ना, नहीं होना चाहिए था, यहाँ पर अड़ा होना चाहिए था। तो यहाँ पर हो जाता रामेणो। तो यहाँ पर अड़ा समझेगी, अड़ा। सीता रामेण न गच्छति। तो यहाँ पर हो जाएगा बिना। रिक्तस्थानाय उचितम् अव्ययपदं चिनोतु। नक्षत्राणि सन्ति। तो कति। रिक्तस्थानाय उचितम् अव्ययपदं चिनोतु। मम भ्राता अस्ति। तो अन्यत्र। परितः उभयतः इति अनयोः प्रयोगे का विभक्ति भवति। द्वितीया। यस्मात्
रक्षति तस्य का विभक्ति भवति? तो पंचमी। कौन सः कस्मै द्रोह्यति? तो कृष्णाय। रिक्तस्थानाय शुद्धम उत्तरम चिनोतु। पयोहिमं रोचते। तो बालिकायै। सः योगे का विभक्ति भवति? तृतीया। दक्षिणतः वृषभः निद्राति। तो मंदिरस्य। साधनार्थे विभक्ति भवति? तो यहाँ पर तृतीया। अन्तः दक्षिणतः वामतः इत्यादीनां प्रयोगे विभक्ति भवति? तो यहाँ पर षष्ठी। भवत शब्दस्य आधारेण रिक्तस्थानाय उचित विकल्पं चिनोतु। अहं जानामि। तो भवन्तं। दानार्थे का विभक्ति भवति? चतुर्थी। बिभेति इति अस्मिन् क्रियापदयोगे का विभक्ति भवति? तो पंचमी। स्नेहाति इति अस्मिन् योगे का विभक्ति भवति? सप्तमी। द्वितीया विभक्ति भवति? तो कर्मार्थे। प्रथमा विभक्ति कस्मिन् अर्थे भवति? तो संबोधनार्थे। बालिकाभिः सह क्रीडतु न तु बालिकाभिः सह। तो यहाँ पर हो गया विनीताभिः अविनीताभिः। तो यहाँ पर पहले से हो जाएगा। विष्टौ कदाचित् वृक्षाणां पतनं भवति न। तो यहाँ पर उन्नतानां वामनानां। पहला। सः लताभ्यः च पुष्पाणि चिनोति। तो कोमलानि मनोहराणि। चौथा। हे भगवन् शक्तिं यच्छतु यया कार्यं साधेयम्। तो यहाँ पर हो गया तादृशीं सर्वं। परीक्षायां छात्राः अनुत्तीर्णाः भवन्ति च उत्तीर्णाः भवन्ति। तो यहाँ पर हो जाएगा आलसाः परिश्रमशीलाः। परिश्रमशीलाः। भवन्तः आपणं गत्वा च लेखनीं क्रीणन्तु। तो यहाँ पर होगा सुंदरीं उत्तमाम्। अग्रजः अद्य प्रातः शीघ्रम् अतः सः सर्वाणि कार्याणि। तो यहाँ पर उत्थितवान् कृतवान्।
सा माम न तु न वा। तो आहूतवती स्मृतवती। दूसरा, स्वामी कर्मकराय धनम कार्यम च गतवान। तो दत्वा सूचित्वा। रुग्णः जनः च न शक्नोति। तो उत्तिष्ठति उपविशति। मकराः सरोवरे सन्ति। तो के। नौकाः नद्यां प्रवहन्ति। कस्याम्। अर्चकः मालाभिः अलङ्कारं करोति। तो काभिः। शिक्षकः छात्रान् सूचयति। तो कान्। उद्यानस्य नाम सर्वे जानन्ति। कस्य। पाकशालायां भोजनम् अस्ति। तो कस्याम्। कस्याम्। दर्शकाः नर्तकीः पश्यन्ति। तो काः। माता भोजनशालायाः आगच्छति। तो कस्याः। 10 खगाः डयन्ते। तो कति। भवतीभ्यः सह कार्यक्रमान् आयोजयति। तो काभ्यः। अहं भवत् सह वार्तालापं करोमि। तो भवता। एतद् भिक्षुकः धनं स्वीकरोति। तो एतस्मात्। मित्रं भवत् कार्यं करोति। तो भवते। श्रीमन् भवान् तद् किं ददाति। तो यहाँ पर तस्मै। भवान् किम् अस्ति। तो भवान् कः अस्ति। तद् अहं जानामि। तम। समझेगा। शिक्षकः अस्मत् बोधयति। तो अस्मान्। कर्मकरः आनन्दः कार्यं करोति। तो आनन्देन। सर्व कार्यं कुर्वन्ति। तो यहाँ पर सर्वाः। अंतिम। भवत् पुस्तकं पठिष्यन्ति। तो भवन्तः पुस्तकं पठिष्यन्ति। धन्यवादः। नमो नमः। नमस्कारः।